वयं वर्गस्य प्रारम्भं कुर्मः। आरम्भे कश्चन उपोद्घातः भवति, तदनन्तरं अन्ते वयं किमपि वक्तव्यं चेत् प्रष्टव्यं चेत् प्रष्टुं शक्नुमः। आरम्भे उपोद्घातरूपेण किञ्चित् वदामि। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। संक्षेपेण कठोपनिषत् संग्रहेण उच्यते। वयं सहना भवतु इति शान्तिपाठं वदामः। एषः शान्तिपाठः यजुर्वेदे विद्यमानः। उपनिषत् इति विषये आरम्भे वक्तव्यं भवति। सर्वे उपनिषत् इति शब्दं श्रुतवन्तः एव स्याम। उपनिषदाम् उद्भवस्थानं भारतदेशः अस्ति। अत्रत्याः पवित्रनद्यः कति उपनिषद् ऋषीन् दृष्टवत्यः स्युः इति वयं न जानीमः। उपनिषत् इति स्त्रीलिंग शब्दः अस्ति। अतएव भगवद्गीता इति प्रयुज्यते। वयं व्यवहारे कुर्मः इति कारणेन भगवद्गीता इति साधारणतया वदामः, किन्तु व्याकरणानुसारं भगवद्गीता इति न भवति, भगवद्गीतम् इत्येव भवेत्। यतः कदा भगवद्गीता इति भवति इत्युक्ते तस्य अनन्तरं कश्चन स्त्रीलिङ्गशब्दः यदि स्यात् तर्हि एव भगवद्गीता इति प्रयोगः भवति। अनन्तरं कः शब्दः अस्ति इत्युक्ते भगवद्गीतासु उपनिषत्सु। भगवद्गीता उपनिषत् इत्येव तस्य नाम। भगवद्गीता उपनिषत्। भगवद्गीता एषा उपनिषत् स्त्री अस्ति। सुंदरी भट्टत्रिः नारायणीये वदति उपनिषत् सुंदरी मंडलैः इति। उपनिषत् इति एक स्त्री रूपेण सः वर्णितवान् अस्ति। वस्तुतया चिन्तयामः चेत् अस्मिन् लोके एतत् ज्ञानं प्राप्तुं सर्वे अधिकारिणः एव। ये मया एतस्मात् संसारात् मुक्तिः प्राप्तव्या इति इच्छन्ति, ते सर्वेपि अस्य अधिकारिणः एव भवन्ति। विवेकचूडामणि ग्रन्थे शंकराचार्यः वदति, जन्तूनां नरजन्म दुर्लभम् अतः पुंस्त्वं ततो विप्रता तस्मात् वैदिक धर्म मार्ग परता विद्वत्वम् अस्मात् परम् आत्मानात्म विवेचनं स्वनुभवो ब्रह्मात्मना संस्थितिः मुक्तिर्नो शतकोटि जन्म सुकृतैः पुण्यैः विना लभ्यते इति शंकराचार्यः वदति। जन्तूनां नरजन्म दुर्लभं नरजन्म प्राप्य तत्रापि पुंस्त्वं वैदिक धर्मानुसारेण
जीवनं कृत्वा वेद प्रतिपाद्यस्य ज्ञानस्यापि अनुसंधानं कृत्वा तस्मिन् शंकराचार्य वदति साक्षात्कार मार्गे यः तिष्ठति तत्तु सरलतया न लभ्यते। वदति शतकोटि जन्म सुकृतैः पुण्यैः एव एतस्मिन् मार्गे स्थातुं शक्यते। कोटि जन्मनां पुण्यस्य फलम् एतस्मिन् मार्गे स्थितिः इति शंकराचार्यः वदति। अपरश्लोके तस्य रिवर्स् रूपेण सः वदति एतादृशम् उत्तमं जन्म प्राप्य तत्रापि पुंस्त्वं प्राप्य श्रुतिपारदर्शनं प्राप्य यः आत्ममुक्तौ न यतेत सः मूढधीः आत्मः इति सः वदति। आत्महत्यां करोति स्वं विनिहन्ति असद्ग्रहात् लब्ध्वा कथञ्चिन् नरजन्म दुर्लभं तत्रापि पुंस्त्वं श्रुतिपारदर्शनं यस्त्वात्ममुक्तौ न यतेत मूढधीः सत्त्वात्मः स्वं विनिहन्ति असद्ग्रहात्। एतादृशम् उत्तमं जन्म प्राप्य मुक्तिं प्राप्तुं यः न यतेत सः आत्महत्याकरण समान पापं सः करोति। शरीरस्य हननार्थम् आत्महत्या इति शब्दः प्रयुज्यते। यः आत्मानं हन्ति सः आत्मः। कथम् आत्मनः नित्योपलब्धस्य आत्मनः हननम् इत्युक्ते सः ईशावास्योपनिषद् भाष्ये वदति तिरस्करणात् अविद्यादोषेण विद्यमानस्य आत्मनः तिरस्करणात् सर्वेपि आत्महनः एव। यदि कस्यचित् वस्तुनः तिरस्कारं वयं कुर्मः तिरस्करणादेव सः आत्महत्यां कृतवान् इति सः वदति। आत्महत्या सदृशम् अस्ति एतत् इति तिरस्करणमेव मार्गः आत्महत्यायाः। यदि कस्यचित् तदेव ब्रह्महत्या इति वदन्ति। हत्या नाम तस्य तिरस्करणमेव। यस्य तिरस्करणं करोति तद् तस्य हननतुल्यम्। ज्ञानिनः अपि एवमेव अवगणनया ज्ञानिनः हननम् इत्येव भवति। अतः नित्यसिद्धं चेदपि आत्मस्वरूपम् अवगणनया हतं भवति। अस्मिन् श्लोके पुंस्त्वम् इति एकः शब्दः प्रयुक्तः अस्ति। पुंस्त्वम् इत्युक्ते केवलं पुरुषशरीरम् इति अत्र अर्थः न उक्तः। सायणाचार्यस्य भाष्ये अस्ति इति वदन्ति पुंस्त्वम् इत्युक्ते पुरुषशरीरं स्त्रीशरीरम् इति न, तस्य नाम पौरुषम् इति वदति। पौरुषं नाम जीवनस्यैव विद्यमाना काचित् शक्तिः इति वयं वदामः। ईश्वरेण दत्तं पौरुषम् इत्यस्य अर्थः कः इत्युक्ते वयं यत्र कुत्रापि भूमौ उपविशामः इति चिन्तयतु। तदा तत्र किमपि एकं वस्तु एकं डिस्टर्बिंग एलिमेंट एकम् अस्ति चेत् वयं किं कुर्मः? ततः दूरे उपविशामः। एतस्य नाम एव पौरुषम्। यद् अस्मान् पीडयति, यद् अस्माकं कृते कष्टं ददाति ततः दूरे यथा वयं तिष्ठामः तस्य नाम एव पौरुषमेकं लघु उदाहरणम्। एवं संसारस्य एतस्य दुःखं दृष्ट्वा ततः निवृत्तिः भवेत् इति वयं पश्यामः। पूर्णा निवृत्तस्थितिः भवेत् इति वयम् इच्छामः। तस्य नाम एव पौरुषम्। तत् पौरुषं लोकस्य सर्वेषु कार्येषु सम्यक् कार्यं करोति।
मया सम्यक् पठित्वा विद्यालये वा महाविद्यालये वा प्रथमं स्थानं प्राप्तव्यं, विद्यालये प्रथमं स्थानं, महाविद्यालये अग्रे मया स्थानं प्राप्तव्यं, ततः उद्योगः प्राप्तव्यः, जीवने वयं सम्यक् अग्रे आगच्छामः इति सर्वं वयं पश्यामः। तदेव सामर्थ्यं यदि अध्यात्मे भवति, ईश्वरस्य साक्षात्काराय भवति, आत्मज्ञानं प्राप्तव्यम् इति भवति चेत्, इतस्ततः अहं गच्छन् अस्मि, साक्षात् वेदान्तमेव वक्तुं प्रयत्नं कुर्वन् अस्मि। आत्मज्ञानं प्राप्तव्यम् इति दशायां तत् पौरुषम् आगतं चेत्, इत्युक्ते तद् पौरुषं महिलायाम् आगतं, स्त्रियाम् आगतं चेदपि सायणाचार्यः वदति, एक प्रयोगं करोति, श्मश्रुवती पुरुषः इति। श्मश्रुवान् पुरुषः इत्येव प्रसिद्धं। श्मश्रु इत्युक्ते मीसे, तमिळ् मध्ये वदति मीसवच्च आम्बळ इति वदति। तादृशं पौरुषं यस्य आगतमस्ति सा स्त्री अपि श्मश्रुवती पुरुषः। तद् पौरुषम् आगतं चेत् यः आत्मसाक्षात्काराय यतते सः पुरुषः इति वदति। तदेव पौरुषम् अत्र पुंस्त्वम् इति उक्तवन्तः। रिवर्स् आर्डर् मध्ये वेदः किं वदति? वेदः, वेदाः, किं लिङ्गम्? कर्मकाण्ड वेदभागः पुल्लिङ्गे अस्ति, उपनिषत् स्त्रीलिङ्गे अस्ति, एकरीत्या फेमिनैन् अस्ति उपनिषत्। यतः पूर्णः कर्मकाण्ड वेदभागः कृत्वा प्राप्नोतु, कृत्वा प्राप्नोतु, किमपि कृत्वा प्राप्नोतु इति दशायामेव अस्ति। किमपि कर्म करोतु फलं प्राप्नोतु, कर्म करोतु फलं प्राप्नोतु, कर्म करोतु फलं प्राप्नोतु। अस्यां दशायां यदा कृत्वा प्राप्नोति इत्यत्र वैराग्यं सः प्राप्नोति। यदा सः ईश्वर कृपां स्वीकर्तुम्, इत्युक्ते यथा भक्ति मार्गे शरणागतिः इति वदामः, ज्ञानमार्गे तस्य नाम एव श्रवणम्। श्रवणाय कदा कश्चन जनः अधिकारी भवति इत्युक्ते उपनिषत् वदति, अहं किमपि कृत्वा प्राप्नोमि इत्यत्र वैराग्यम् आगच्छति। तदा परीक्ष्य लोकान् कर्मचितान् ब्राह्मणो निर्वेदमायात् नास्ति अकृतः कृतेन तद्विज्ञानार्थं स गुरुमेव अभिगच्छेत् समित्पाणिः श्रोत्रियं ब्रह्मनिष्ठम्। एषः कठोपनिषत् मन्त्रः न, एषः मुण्डकोपनिषत् मन्त्रः अस्ति। मुण्डकोपनिषत् किं वदति इत्युक्ते, परीक्ष्य पुनः पुनः ईक्षणं कृत्वा दृष्ट्वा कुशाग्रबुद्ध्या विशकलनं कृत्वा किं कर्मचितान् लोकान्, पुनः पुनः कर्मभिः प्राप्यमाणान् लोकान् सर्वमपि शाश्वतं न नश्वरम् इति ज्ञात्वा एकः कर्म करोति, एकं कर्म कार्यं करोति, तस्य फलं किं? सम्यक् जागरूकतया श्रोतव्यं। लोके वयं कर्म कुर्मः, कार्यं कुर्मः, अस्माकं श्रद्धा सामान्यतया कुत्र गच्छति इत्युक्ते ततः किं फलं लभ्यते इत्यत्रैव भवति। ते कर्माणि कृत्वा किं साधितवन्तः, लोके कर्मकरणेन किं प्राप्तवन्तः, तत्रैव श्रद्धा। अथवा एतत् कार्यतः कियत् रेकग्निशन् लब्धं, तत्रैव श्रद्धा। शास्त्रं कुत्र श्रद्धां करोति इत्युक्ते,
भवान् किं करोति इति विषये शास्त्रं श्रद्धां न करोति। भवान् कुत्र तिष्ठति इत्यत्रैव शास्त्रस्य श्रद्धा। एतत् सर्वं कृत्वा भवतः स्थितिः का, भवान् कथम् अस्ति, एतत् सर्वं कृत्वा अस्माकम् अन्तः एकं पुष्पं विकसति वा, हृदय पुष्पं विकसति वा इत्येव पश्यति शास्त्रम्। कर्म कदा पूर्णं भवति इत्युक्ते क्षीरसमुद्र मथनं कृत्वा एकम् अमृतं स्वीकरोति इव लौकिककर्मणः फलं किम् इत्युक्ते तस्मिन् कर्मणि वैराग्यमेव, सम्यक् श्रोतव्यं, वैराग्यमेव फलं, पर्याप्तम् इति भावः। वस्तुतः अन्यत् फलं सर्वं फलं न, अन्यत् फलं सर्वम् अग्रिमकर्मणः कृते एकं बीजम् एव। एककर्मतः पुनः किं भवति इत्युक्ते अग्रिमकर्म प्रति तत् बीजरूपेण पतति, एतदेकं कण्टिन्यूएशन् एव भवति। वयं यत् फलम् इति वदामः तदेव रमणभगवान् तमिळ् मध्ये एकं प्रयोगं करोति। வினையின் விளைவு விழிவுற்று வித்தாய் வினை கடல் வீழ்த்திடும் உந்தீபர வீடு பெறல் இல்லை உந்தீபர। संस्कृते कृति महोदधौ पतन कारणं फलम अशाश्वतं गति निरोधकम् इति बहु संक्षेपेण संस्कृते उक्तं, किन्तु तमिळ् भाषायां तस्य उत्तम विस्तारः कृतः। विनयिन् विळैवु, विनयिन् विळैवु, कर्मणः आफ्टर् एफेक्ट्, कर्मणः फलं किम् इत्युक्ते विळिवुट्रु वित्ताय् बीजरूपं प्राप्य तत् कर्म बीजरूपं प्राप्य एव नाशं प्राप्नोति। तस्मात् बीजात् अपरं कर्म आगच्छति। अतः कदापि अस्य कर्मणः समापनमेव न भवति। अतः कर्मणां फ्रूइशन्, कर्मणाम् अनुग्रहः कः इत्युक्ते वैराग्यं, तदेव तस्य फलम्। एवं लोकव्यवहारे पर्याप्तम् इति बुद्धिः अन्तः आगता चेत् तदा गुरोः वाक्यं सम्यक् कार्यं करोति। वेदान्तश्रवणाय वयमपि अधिकारिणः भवामः, नो चेत् सर्वत्र सन्देहः एव भवति। प्रश्नान् पृच्छन्तः भवामः, एतत् कथं, तद् कथम्, एतत् कथं साधनीयम् इत्यादि प्रश्नान् वयं पृच्छन्तः, कारणं तदेव लोके वयं जानीमः। ब्रह्मविद्या इति एकः नूतनः विषयः। यः कोऽपि कष्टं कार्यं किमपि करोति चेत् एतत् ब्रह्मविद्या वा इति पृच्छति, किन्तु ब्रह्मविद्या कठिनं कार्यं न, अतीव सरलं कार्यं, यतः तत्र चलनमेव न आवश्यकम्। चलनं करोति चेत् कार्याणि भवन्ति। शङ्कराचार्यः भजगोविन्दे वदति, निश्चलतत्त्वे जीवन् मुक्तिः। वैकुण्ठे भगवान् विष्णुः एकवारं स्वस्य कर्णम् एवं कृतवान्, तदा तस्मात् द्वौ राक्षसौ असुरौ आगतौ, विष्णुकर्णमलोद्भूतौ इति द्वौ आगतौ। केवलं किञ्चित् कर्णं चालितवान् तावदेव, तदा द्वौ आगतौ। अतः ईषत् कर्म करोति चेदपि ततः तदेव कठिनं, किन्तु निश्चलतत्त्वं तदेव तमिळ् मध्ये तस्य उत्तमः प्रयोगः। निश्चलतत्त्वम् इत्यस्य सुम्मा इरु। अस्माकं सर्वे पूर्वतनाः गुरवः एतस्य उपदेशं कृतवन्तः, एतदेव शास्त्रं वदति। यतः कार्यकरणं वयं सम्यक् जानीमः, किन्तु सा सत्ता, तत् स्वरूपं यदस्ति तद् वयं बहु कठिनम् इति चिन्तयामः। करणं सरलं, स्वस्वरूपेण अवस्थानं कठिनं कार्यम् इति वयं चिन्तयामः।
स्वरूपेण भवनं कठिनम् अन्यत् किमपि भवतु इति वदति चेत् तत् बहु सरलम् इति वयं तदेव वयम् इच्छामः। अतः कर्मणः फलं वैराग्यम्। तदेव अस्मिन् मुण्डकोपनिषत् मन्त्रे वदति एकं पदं, निर्वेदम् आयात्। निर्वेदम् इति एकः शब्दः, वैराग्यम् इत्यस्य मुण्डकोपनिषदि प्रयुक्तः शब्दः निर्वेदम्। वेदः एव स्वयं वदति निर्वेदमायात्। निर्वेदं वैराग्यम् इत्यस्य अन्यत् किमपि पदं प्रयोक्तुं शक्यमासीत्, किन्तु वेदः एव निर्वेदमायात् इति वदति। इत्युक्ते भवान् वेदम् अतीत्य अग्रे गच्छतु। इत्युक्ते यथा माता शिशुं स्वीकृत्य उन्नीय स्थापयति, एवं वेदः भवान् लोकम् अतीत्य गच्छतु इति प्रेरयति। अन्य कस्मिन्नपि रिलिजियन् मध्ये, अन्य कस्मिन्नपि धर्मे माम् ओवर्टेक् कृत्वा, माम् क्रॉस् कृत्वा अग्रे गच्छतु इति न वदति। वयं यद् वदामः तदेव प्रमाणं, तदेव श्रोतव्यम् इति वदति। किन्तु वेदः, अस्माकम् एषः वैदिकः धर्मः एव वदति भवान् एतद् अतीत्य गच्छतु। गीतायामपि कृष्णः वदति त्रैगुण्य विषया वेदाः निस्त्रैगुण्यो भवार्जुन। विषयेषु सर्वेषु गुणाः सन्ति, अतः हे अर्जुन भवान् गुणान् अतीत्य गुणातीतो भवतु इति अस्माकं शास्त्रम् अस्मान् उपदिश्यति। तदा तत् कर्म वैराग्यं ददाति। बाह्यं लोक विषय ज्ञानं वा अन्यत् किमपि कर्म फलं वा एतद्वयमेव भवति। अन्य लोक विषय ज्ञानं कर्मणः फलं वा प्राप्तुं तस्य इच्छा समाप्ता। अस्माकं लोककार्यं त्यक्तुम् इच्छा एव न भवति। जनाः सामान्यतया संस्कृतकार्यं वा समाजकार्यं वा एतत् सर्वं सरलतया त्यक्त्वा गन्तुं चिन्तयन्ति। कर्मफलेपि अस्य वैराग्यं, लोकज्ञानेपि अस्य वैराग्यम् आगतम्। तत्र किम् अभवत्, अत्र किम् अभवत्, कुत्रापि मनः न गच्छति। अहमेव सर्वं कार्यं करोमि इत्यपि भावः अपि भवति। एकः विनोदः, एकः पतिः वदन् आसीत्, अस्माकं गृहे प्रमुखकार्याणां निश्चयं सर्वं अहं करोमि, मम पत्नी साधारणकार्याणां विषये निश्चयं करोति इति मित्रं वदन् आसीत्। तदा मित्रं पृष्टवान्, प्रमुखकार्याणां निश्चयं भवान् किं करोति? तदा सः उक्तवान्, देशस्य आर्थिकस्थितिः कथं भवेत्, भारतं पाकिस्तानेन सह युद्धं कदा कुर्यात्, एतादृशेषु प्रमुखविषयेषु निश्चयम् अहं करोमि। तर्हि भवतः पत्नी कानि साधारणकार्याणि निश्चिनोति इत्युक्ते, गृहे मम पुत्रेण कस्मिन् विद्यालये पठनीयं, पुत्र्याः कदा विवाहः कारणीयः, एतादृशानि साधारणकार्याणि मम पत्नी करोति। अतः अहं चिन्तयामि एतादृशं सर्वमपि कार्यम् अहमेव कुर्वन्नस्मि इति तस्य चिन्तनमपि भवति। एतस्य विषये एव सदाशिवब्रह्मेन्द्रः अपि वदति। यस्य महाज्ञानी आसीत्, करूरे नेरूर् इति एकं स्थानमस्ति, यत्र अस्माकं भाष्यम् इति शिक्षणकेन्द्रं समीपे अस्ति, महादानपुरं। तत् समीपे नेरूर् इति स्थाने सदाशिवब्रह्मेन्द्राणाम् अधिष्ठानमपि अस्ति। अद्वैतवेदान्तसिद्धान्तस्य अतीव ग्रन्थरत्नानि स्वामिनः रचितवन्तः। ते वदन्ति जिज्ञासा निवृत्तिः। लोके मया किं प्राप्तव्यम् इति प्रश्नं करोति चेत् तदा ते वदन्ति किं त्यक्तव्यम् इति पृच्छतु। कुत्र प्रवर्तनीयम् इति न, कस्मात् निवृत्तिः प्राप्तव्या। एतत् शृणुमः चेत् अस्माकं सर्वेषां मनसि अपि आनन्दः भवति।
सर्वकर्म फल त्यागं कुरु इति भगवान् वदति चेत् वयं चिन्तयामः फलत्यागं किं, वयं सर्वकर्माणि अपि त्यजामः, सर्वकर्माणि अपि वयं पूर्वमेव त्यक्तवन्तः अपि, अस्माकम् अनुष्ठानम् अन्यत् सर्वं वयं पूर्वं त्यक्तवन्तः, केवलं भवतः वाक्यस्य प्रतीक्षा आसीत् तावदेव। मनुष्याणां सर्वेषाम् एतत् सर्वं त्यक्तुं सर्वदा इच्छा भवति एव। विवेकचूडामणौ शङ्करः वदति उपासना कर्मकाण्डम् एतस्य सर्वं रोल् किम् इत्युक्ते भवतः चित्तं शुद्धं कर्तुमेव। अस्य उदाहरणमपि एकं सर्वदा वदन्ति, पोल् वाल्ट् जम्पिङ्ग् कुर्वन्ति, यदा पोल् वाल्ट् मध्ये एकः दीर्घः दण्डः भवति, सः दण्डः आवश्यकः किं निमित्तम् इत्युक्ते भूमौ स्थापयित्वा उपरि गमनाय, उपरि गमने तत्र पुनः अन्यः एकः दण्डः भवति, सः दण्डः अतीत्य गन्तव्यः, तत् गन्तव्यं चेत् एषः यः दण्डः गृह्यमाणः अस्ति असौ दण्डः त्यक्तव्यः। यदि एतं दण्डं न त्यजति तर्हि क्रॉस् करणसमये डेञ्जरस् एव, सः दण्डः पतति, भवान् जयं न प्राप्नोति, भवान् कूर्दनं यशस्वितया कर्तुम् अशक्तः भवति। अतः ज्ञानं यदा प्राप्तव्यं तदा एतत् त्यक्तव्यम्, एतानि कार्याणि त्यक्तव्यानि भवन्ति। तर्हि कर्मणां स्थानं किम् इत्युक्ते चित्तस्य शुद्धये कर्म। विवेकचूडामणौ शङ्करः वदति न तु वस्तु उपलब्धये, तैः भवान् वस्तु प्राप्तुं न शक्नोति। इत्युक्ते कर्ता अस्ति चेदेव कार्यं भवति, किन्तु कर्ता अस्ति चेत् समाधिस्थितिः अपि न भवति, पूर्णता न भवति। कर्ता यदा गच्छति तदा एव कर्म अपि सुन्दरं भवति। कोऽपि एकः ज्ञानी उक्तवान्, एका नर्तकी नृत्यं करोति, कदा तत् नृत्यम् अतीव सुन्दरं मनोहरं रसिकानां चित्ताकर्षकं भवति इत्युक्ते यावत् पर्यन्तं तत्र नर्तकी नृत्यति इति भावः अस्ति तावत् पर्यन्तम् अलौकिकम् आनन्दं रसिकाः प्राप्तुं न शक्नुवन्ति। नर्तकी गच्छेत् नृत्यमेव भवेत्, तत्र यदि नृत्यमेव अस्ति तर्हि तत् जनानाम् अन्तः प्रविशति। अतः कर्ता अवशिष्टः भवति एव सर्वदा। अतएव तिरुमूलर् वदति सेत्तुत्तान् तिरिन्दारे, जीवन्नेव भवान् मृतः इव यदि अटति तर्हि भवान् ज्ञानी इति अर्थः। अतः प्रेप्सा निवृत्तिः, एतत् सर्वं सदाशिवब्रह्मेन्द्राणां वाक्यं। चिकीर्षा निवृत्तिः, किमपि कर्तुम् इच्छा, किमपि प्राप्तुम् इच्छा, जिज्ञासा निवृत्तिः, किमपि ज्ञातुम् इच्छा, संकल्प निवृत्तिः, भय निवृत्तिः, द्वैत निवृत्तिः, किमपि मया संकल्पः करणीयः इति इच्छातः निवृत्तिः। एवं मनसि बहवः भ्रमाः भवन्ति, तत्र किमपि अस्ति वा, अत्र किमपि अस्ति वा। अतएव गुरुः अस्मान् दर्शयति इति, यथा कोशे किमपि नास्ति इति दर्शयितुं कोशम् उद्घाटयन्ति अथवा स्यूतम् उद्घाट्य दर्शयति, तद्वत् गुरुः वदति पश्यतु भवान् अत्र प्राप्तव्यं प्राप्तव्यम् इति आगच्छति, अत्र किमपि प्राप्तुं नास्ति, उल्टा कृत्वा दर्शयति। भवतः भ्रमः मास्तु, भवतः भ्रमं निवार्य स्पष्टतया आगच्छति। एषः एव कर्मणः अनुग्रहः। एतं मार्गमेव अस्माकं ऋषयः दर्शितवन्तः। लौकिकानि कार्याणि एव कुर्वन् अस्ति चेत् एषः रक्षणं न प्राप्नुयात्। अतः चित्तशुद्ध्यर्थं वैदिक कर्माणि, समाजकार्याणि, संस्कृतकार्यं दर्शयति। एतत् संस्कृतकार्यमपि तदर्थमेव अस्ति। तदपि कार्यं कथं करणीयम्, एकः प्रश्नः भगवद्गीतायां सर्वदा विद्यमानः प्रश्नः, कथम् अस्माभिः कार्यं करणीयं। गहना कर्मणो गतिः, कृष्णः एव वदति गतिः कर्मणाम् अतीव गहना अस्ति। तत् कर्म ईश्वरार्पणबुद्ध्या फलम् ईश्वरे अर्पयित्वा
चित्तं शुद्धं कृत्वा चित्तं यदा संस्कृतं चित्तं भवति तदा वैराग्यम् उत्पद्यते। एषः एव अस्माकं सम्प्रदायः। केषाञ्चित् जनानां पूर्वसंस्कारबलात् यस्यां कस्याञ्चिदपि अवस्थायां स्थितौ वैराग्यं भवेत्, ज्ञातुमेव न शक्यते, तद् अवगन्तुं न शक्यते। तर्हि अस्मिन् मन्त्रे तद्वैराग्ययुक्तः कथं गुरुं प्राप्नुयात् इत्युक्ते समित्पाणिः श्रोत्रियं ब्रह्मनिष्ठं भवान् प्राप्नोतु। सर्व उपनिषदां प्रमाणभूतम् एतं मुण्डकोपनिषत् मन्त्रम् अहं वदामि। एषः किं करोति इत्युक्ते समित्पाणिः कर्मफलम् एतत् युगलं सर्वदा तिष्ठन्नेव आसीत्। किमपि मया लोके साधनीयम्, अस्मिन् लोके न शक्यते, मरणानन्तरं परलोके किमपि प्राप्तव्यम् इति एतस्मात् लोकद्वयादपि वैराग्यं प्राप्तव्यम्। अस्मिन् लोकेपि प्राप्तुं किमपि इच्छा नास्ति, मरणानन्तरमपि कुत्रापि गन्तुम् इच्छा नास्ति। यथा स्वामी विवेकानन्दः वदति, भवता मरणानन्तरं कुत्रापि गन्तव्यं नास्ति, अस्मिन् जियोमेट्री मध्ये एव भवान् भवितुं शक्नोति। अत्रैव स्वस्वरूपे अबैड् कर्तुं एषः यदा सिद्धः अस्ति इत्यतः एषः जानाति यत् एवमेव ज्ञातुम् एकं शास्त्रम् अस्ति। एतत् सर्वं वयम् अत्र स्मः, इदानीं शृण्वन्तः स्मः। अस्माकं बैक् मध्ये एतत् ज्ञानं स्पष्टं भवति चेत् कार्यं शीघ्रं भवति। एवम् एषा विद्या अस्ति। विद्या किं करोति इत्युक्ते अस्मान् क्षणेन पूर्णान् करोति, यदि वयम् अधिकारिणः स्मः चेत्। वैराग्यम् अस्ति चेत् अन्य कस्मिन्नपि विषये वयं चिन्तां कुर्वन्तः न चेत्। तस्य उदाहरणं वदति, एकः चोरः एकस्मिन् सदसि अस्ति इति चिन्तयतु। चोरस्य दृष्टिः कुत्र भवति? कस्य स्यूतात् अहं किं स्वीकृत्य गच्छामि? अन्य यत्किमपि भवतु, तत्र मेलनं भवतु, भाषणं भवतु, तत्र कुत्रापि तस्य श्रद्धा न भवति। तस्य श्रद्धा कुत्र भवति इत्युक्ते कस्माच्चिदपि धनम् अपहृत्य स्यूते स्थापयित्वा मया इतः गन्तव्यम् इति यथा सः चिन्तयेत्। एकस्य चोरस्य दृष्टिः इव अस्माकमपि एतत् सत्यं मात्रं ज्ञातुं जिज्ञासा अस्ति चेत् एतेन श्रवणेन एव पूर्णम् अनुभवं वयं प्राप्तुं शक्नुमः। यदि तत् नास्ति तर्हि श्रवण अनन्तरम् अन्यानि सोपानानि अपि शास्त्रेषु उक्तानि सन्ति। मननं, निदिध्यासनं, चित्तशुद्ध्यै करणीयाः अन्ये प्रयत्नाः इति सोपानरूपेण क्रमेण कार्याणि सन्ति। अतः मुमुक्षुः श्रवणाय श्रवणं कर्तुं ब्रह्मनिष्ठस्य गुरोः समीपं गत्वा समिधं ददाति। समित् अस्ति, समित्पाणिः इत्येव अत्र अस्ति, समिधं ददाति। एषः सामान्यः अर्थः। अग्निकार्यस्य उपयोगाय भवति समित् इति वस्तु। तदेकं सिम्बल् अस्ति। तां समिधं सः गुरवे ददाति। समित् अन्यदपि एकं सूचयति, एतस्य कर्म सूचयति, एतस्य कार्यं सूचयति। सः गुरुः किं करोति? समिधं स्वीकृत्य अग्नौ स्थापयति। एतस्य अन्यमेकम् अर्थमपि ज्येष्ठाः वदन्ति। कुत्र ब्रह्मनिष्ठं ज्ञानिनं भवान् पश्यति इति वक्तुं न शक्यते, कियत् कालं तेन सह भवितुं शक्यते इत्यपि वयं न जानीमः। तत्समये भवान् समिधः अन्वेषणमपि कर्तुं न शक्नोति। तदर्थमपि समयं भवान् पश्यन् मा भवतु, तावदपि अजागरूकता भवतः मा भवतु। सम्यक् इतौ पाणि, समित्पाणि इत्यस्य अन्यः अर्थः पाणिद्वयमपि अञ्जलिबद्धं कृत्वा नमस्कृत्य
भवान् श्रवणं करोतु समिधा अन्वेषणं कुर्वन् मा भवतु समित्पाणिः श्रोत्रियं ब्रह्मनिष्ठम् शंकराचार्यः गुरोः लक्षणमपि वदति गुरुः कीदृशः भवति यथा शिष्यस्य लक्षणं वदति विवेकचूडामणौ आचार्यः कथं भवेत् श्रोत्रियः अवृजिनः अकामहतः यो ब्रह्मवित् तमः ब्रह्मण्युपरतः शान्तः निरिन्धन इवानलः अहैतुक दया सिन्धुः बन्धुः आनमतां सताम् एतावन्ति लक्षणानि आचार्यस्य वदति एक डिक्शनरी एव रेफरेन्स पॉइंट एव अस्ति विवेकचूडामणि आचार्यस्य शिष्यस्य लक्षणम् अवगन्तुम् अतीव उत्तमतया यतः तैत्तिरीयोपनिषदि वारं वारम् आगच्छति श्रोत्रियस्य च अकामहतस्य श्रोत्रियः च अकामहतः च एष शब्दः प्रथमं प्रयुक्तः श्रोत्रियः गुरोः एकं लक्षणं गुरुः श्रोत्रियः भवेत् किमर्थम् इत्युक्ते उपनिषत् प्रतिपाद्यम् अद्वैतात्म ज्ञानं दातुं समर्थे अस्मिन् गुरौ संप्रदायगतं ज्ञानमपि भवेत् श्रुतिः इत्युक्ते वेदः श्रुतिज्ञानयुक्तः अपि स्यात् सः एतत् प्रथमं लक्षणम् अस्ति किमर्थं सः श्रोत्रियः भवेत् इत्युक्ते केचन जनाः अहम् एतत् ज्ञानं स्वयमेव प्राप्तवान् एकस्य वृक्षस्य अधः अहम् उपविष्टः आसम् तदा एकः प्रकाशः प्राप्तः एकं ज्योतिः अहं दृष्टवान् एतस्य सर्वम् आरोपार्थं दोषारोपणम् इति न कारणं वयम् एतादृशेषु आध्यात्मिकविषयेषु अनुभवस्य बहु प्राधान्यं दद्मः कः अनुभवः प्राप्तः इति अतः एतद् भवतु किन्तु यः भवता प्राप्तः अनुभवः सः एषः एव वा इति भवता कृते एक दर्पणः एव अस्ति शास्त्रं श्रुतिः श्रुतिः किं करोति इत्युक्ते भवन्तं प्रदर्शयति एतदेव अस्माकं रमण भगवान् वा अथवा रामकृष्णः वा यद् ते साधनाद्वारा एतत् ज्ञानं प्राप्तवन्तः पश्चात् काले यदा ते शास्त्रं शृण्वन्ति एतदेव ज्ञानं मया प्राप्तम् इति ते तुलनां कृत्वा दृष्टवन्तः अतः एतत् ज्ञानं श्रुतिप्रतिपाद्यम् उपनिषत्प्रतिपाद्यं ज्ञानं स्यात् अतः गुरुः अपि तादृशः श्रोत्रियः स्यात् श्रुतिप्रतिपाद्यं विषयमेव सः वदेत् न तु स्वकपोलकल्पितां कथां विवेकचूडामणौ एव शंकराचार्यः वदति एतस्मिन् ज्ञानमार्गे अहं नूतनतया प्रविशन् नास्मि पूर्वऋषयः पूर्वसूरयः अस्मिन् मार्गे गताः अतः हे शिष्य भवतेपि अहं तमेव मार्गं दर्शयामि येनैव याताः यतयोस्य पारं तमेव मार्गं तव निर्दिशामि अहं किमपि नूतनं कार्यं वदन् नास्मि यद् ज्ञानम् आल्रेडी अस्ति यत् ज्ञानं पूर्वमेव अस्ति तत्रैव रसः अहं किमपि नूतनतया कपोलकल्पितं वदामि इत्यत्र रसः न एषः ज्ञानप्रतिपा विषयः शास्त्रेषु विद्यमानः विषयः अस्ति भवानपि एतत् प्राप्नोतु भवानपि स्वीकरोतु इति तत् प्रदर्शयितुं योग्यः स्यात् आचार्यः गुरुः अतः श्रोत्रियः उपनिषत् यां ब्रह्मविद्यां प्रतिपादयति यत् आत्मज्ञानं प्रदर्शयति तदेव अस्य कृते मुख्यं तत् ज्ञानं एषः कथञ्चित् प्राप्नोतु रमणभगवतः विषये वदति सः रमणभगवान् मरणानुभवद्वारा एतत् ज्ञानं प्राप्तवान् इति वस्तुतः सः मरणानुभवेन साक्षात्कारं न प्राप्तवान् केचन जनाः एवं वदन्ति सः मरणानुभवेन साक्षात्कारं प्राप्तवान् इति मरणानुभवं यदा सः प्राप्तवान् तदा सः आत्मविचारं कृतवान् बहवः एतादृशाः मरणानुभवं वयं प्राप्तवन्तः इति वदन्ति किन्तु मरणानुभवं बहवः मरणवत् अन्य दुःखानि प्राप्नुवन्ति चेदपि कति जनाः विचारं कुर्वन्ति कति जनाः एतं साक्षात्कारं प्राप्नुवन्ति
मरणं सम्मुखीकृत्य मरणानुभवजन्यं तत् ज्ञानमेव मुख्यं। तद् ज्ञानमस्ति चेत् सः आचार्यः श्रोत्रियः भवति। अकामहतः स्यात्, सः आचार्यः अकामहतः अपि भवेत्। किमपि प्राप्नोमि वा इतः इति भावः अपि तस्य नास्ति। अहं यं शिष्यं पाठयामि तस्मात् किमपि मया डोनेशन् प्राप्तुं शक्यते वा, अन्यः कोऽपि उपकारः तस्मात् अहं प्राप्तुं शक्नोमि वा, अन्यत् किञ्चित् कैण्ड् रूपेण वा धनरूपेण वा किमपि अहं प्राप्तुं शक्नोमि वा इति सः न चिन्तयति। अतीव मुख्यम् एकं लक्षणम् एतत्। अकामहतः, कामेन हतः नास्ति सः। तदा यदा तज्ज्ञानं तस्य अन्तः ज्वलति तदा तत्र कश्चन धूमः भवति चेत् सः अग्निः न दृश्यते। कठोपनिषदि वक्ष्यति अग्रे, ज्योतिरिव अधूमकः। यदा ज्योतिः भवति तत्र धूमः भवति चेत् ज्योतिः न दृश्यते। धूमः नाम एषा वासना। उपदेशकर्ता यः अस्ति तस्य अन्तः यत्किमपि मोटिव्, यत्किमपि कामना, यत्किमपि डिसैर् अथवा किमपि एम्बिशन् अस्ति चेत् तत् तस्मिन् शिष्ये कार्यं न करोति। इत्युक्ते प्रथमम् आचार्यस्य लक्षणम् उक्त्वा अनन्तरं शिष्यस्य लक्षणम् उपनिषदि वक्ष्यते। मया किमपि प्राप्तव्यं, मया केनचित् भवितव्यम् इति कामपि वासनां विना, इच्छां विना उपदेशः अस्ति चेदेव सः उपदेशः धूमरहितः, वासनारहितः, तत्र किमपि कलरिंग् विना सः उपदेशः भवति। अतएव वदति अवृजिनः अकामहतः। किन्तु मुण्डकोपनिषदि सरलतया उक्त्वा सः समापितवान्, श्रोत्रियं ब्रह्मनिष्ठम् इति उपनिषत् वदति। एतद् ब्रह्म ज्ञात्वा तदेव मम स्वरूपम् इति ज्ञात्वा यः तत्रैव अवस्थितः अस्ति सः ब्रह्मनिष्ठः। अतः कर्मभ्यः मुक्तः एषः मुमुक्षुः। मोक्तुम् इच्छा मुमुक्षा, यस्य सा मुमुक्षा अस्ति सः मुमुक्षुः साधकः गुरुं वदति, भवान् एतां विद्यां मां बोधयतु इति यदा गत्वा पृच्छति तदा गुरुः उपदिशति। एतदेव शास्त्रम् अस्ति। शास्त्रम् इत्युक्ते एष एव मार्गः, एष एव सम्प्रदायः। एक्चुअली उपदिशत्, उपदेशः इति वदामः। उभयत्रापि उप इति आरम्भे उपसर्गः अस्ति। उप इति, दिश् इति धातुः। दिश् इत्युक्ते कः अर्थः? सूचयति। उपदिशति इत्युक्ते समीपे सूचयति, स्वस्वरूपतया दिशति, आत्मस्वरूपतया दिशति, तस्य नाम एव उपदेशः। गुरुः किम् उपदिशति इत्युक्ते भवानेव तत् इति गुरुः उपदिशति, स्वस्वरूपमेव तत् इति प्रदर्शयति इत्यतः उपदेशः इति तस्य नाम। उपदेश एव उपनिषत्। उपनिषत् इत्युक्ते ब्रह्मविद्या इति अर्थः। अस्मिन् कठोपनिषत् भाष्ये एव शङ्करभगवत्पादाः उपनिषत् इति पदस्य अर्थमपि वदन्ति। तत्र एकः धातुः अस्ति, षड्ल इति धातुः। सामान्यतया सर्वेषां शब्दानां मूलं धातुः इति वयं जानीमः। एषः उपनिषत् इति शब्दः अपि आगतः षड्ल इति धातुतः। तस्य धातोः सर्वेषां धातूनाम् अर्थः भवति। यथा डुक्रिञ् करणे, भजगोविन्देपि वदति डुक्रिञ् करणे, नहि नहि रक्षति डुक्रिञ् करणे। तत्र डुक्रिञ् इति, कृञ् इति धातुः, धातोः अर्थः करणम् इति। तद्वत् अत्र षड्ल इति धातोः अर्थः अपि
वदति षद्ल विशरण गति अवसादनेषु। अदेव तस्मिन् भाष्ये सः वदति उपनि पूर्वकस्य षद्ल विशरण गति अवसादनार्थकस्य क्विप् प्रत्ययान्तस्य रूपम् उपनिषत् इति। एवं उपनिषत् इति रूपं सिद्धं। तत्र अन्ते एकः प्रत्ययः क्विप् इति एकः प्रत्ययः, सः सर्वलोपी प्रत्ययः, सः गच्छति, सः न तिष्ठति। उप नि इति उपसर्गद्वययुक्त षद्ल धातुः स एव निषीदति इति पदमपि ततः आगच्छति। उपनिषत् इति तस्य शब्दस्य निष्पत्तिः भवति। उपनिषत् इत्युक्ते तस्य धातोः अर्थः कः? विशरणम्। विशरणम् इत्युक्ते नाशनं, क्षयः, अवशेषं विना ज्वालयति। अनन्तरं गति, गमनमपि तस्य अर्थः। अवसादनम्, अवसादनम् इत्युक्ते शिथिलीकरणम्। गीतायामपि श्लोकः अस्ति, उद्धरेद् आत्मनात्मानं नात्मानम् अवसादयेत्। अवसादनं मा करोतु। अवसादनम् इत्युक्ते भवानेव भवन्तं न तिरस्करोतु इत्युक्ते भवान् भवन्तम् अहम् अशक्तः इति मा चिन्तयतु, शिथिलः मा भवतु इति। एते सर्वे अर्थाः अस्य पदस्य, अस्य धातोः सन्ति। प्रकाशः इत्यर्थः। प्रकाशः, प्रकाशः किं करोति? अन्धकारं नाशयति। किन्तु ब्रिटिश् जनाः यदा विदेशीयाः वा पाल् ड्यूसन्, मैक्स् मुल्लर् सदृशाः यदा एतस्य अर्थं लिखितवन्तः रिसर्च् कृत्वा, तदा ते समीपे उपवेशनम्, उपनिषत्, उप समीपे, निषीदति, उपविशति इति अर्थमेव वदन्ति। भगवत्पादाचार्याः, शङ्कराचार्याः एतद्विषये अवधानमेव न कृतवन्तः इत्यपि इति रीत्या एव लिखन्ति। प्रत्यक्षतया विद्यमानः अर्थः कः? उप समीपे, निषीदति उपविशति, समीपे उपविशति। एतद् वक्तुम् एकं पुस्तकम् आवश्यकं नास्ति, एतद् वक्तुम् एकं शास्त्रम् आवश्यकम् इति नास्ति। शङ्कराचार्यः वस्तुतः एतस्य अर्थस्य अवधानमेव न कृतवन्तः। सामान्यतया भाष्यकाराणां नियमः कः भवति इत्युक्ते, यद् कार्यं भवान् जानाति तत् तेन स्पृशन्ति एव, तद्विषये ते किमपि न वदन्ति। यद् भवान् न जानाति, यद् भवता अवगन्तव्यं तदेव ते वदन्ति। पूर्वपक्षी वदति, पूर्वपक्षी इत्युक्ते शास्त्रपठनसमये प्रश्नोत्तररूपेण यदा भवति, पूर्वपक्षः सिद्धान्तः इति भवति। पूर्वपक्षः इत्युक्ते तत्र सः प्रश्नान् पृच्छति, आक्षेपम् इत्यादिकं करोति, तस्य समाधानं यः वदति सः सिद्धान्ती। पूर्वपक्षः सिद्धान्तः इति भवति। अतः पूर्वपक्षी द्वैतवादी वदति एतादृश कानिचित् टेक्निकल टर्म्स् अपि वयं मध्ये मध्ये शृणुमः। यदा एतादृश उपनिषत् पठनसमये मन्दं मन्दं क्रमेण वयम् अवगन्तुं शक्नुमः, कष्टं न भवति। द्वैती वदति प्रथमं द्वैतम् उपदेष्टव्यं। प्रथमं द्वैतस्य उपदेशं करोतु, अनन्तरम् अद्वैतस्य उपदेशं करोतु, एषा एव लोकरीतिः। तदा भाष्यकारः श्रीशङ्करः वदति न उपदेशार्हं द्वैतं। द्वैतस्य उपदेशः एव करणीयः नास्ति, यतः सर्वं वयं द्वैतमेव जानीमः। अहं भिन्नः, भवान् भिन्नः, सः भिन्नः, एषः भिन्नः, एषा नदी, एषः मनुष्यः, भवान् अहं न। एवं सर्वत्र द्वैतबुद्धिः सर्वेषाम् अस्ति। एतस्य पुनः बोधनाय विशेषप्रयत्नः करणीयः नास्ति। कुत्र प्रयत्नः करणीयः? आवयोः द्वैते सत्यपि वास्तविकम् अद्वैतं विद्यमानं तत्त्वम् एकमेव इति बोधयितुमेव एकं शास्त्रम् अपेक्षितम् इति शङ्कराचार्यः भाष्ये वदति। न उपदेशार्हं द्वैतं स्वाभाविक्या निसर्गरीत्या विद्यमानया प्रकृत्या विद्यमानया अविद्यया जातमात्र प्राणि बुद्धि गम्यं
द्वैतम् जातमात्र प्राणि बुद्धि गम्यं मनुष्यः जातः चेत् तस्य बुद्धौ एषः द्वैत भावः अस्त्येव अतः एतादृश बोधनमेव अस्य लक्ष्यं सूक्ष्म कार्याणाम् अवगमनं यदा वयं शास्त्र प्रवेशं कुर्मः इदानीं वयं प्रविशन्तः स्मः यदा गहनतया वयं शास्त्राध्ययनं कुर्मः एतादृशानि कति सूक्ष्म कार्याणि वदन्तः अग्रे गच्छन्ति इति वयम् अवगन्तुं शक्नुमः यथा नदी प्रवहन्ती नद्याः मनसि भवति अहं नदी अस्मि इति यदा समुद्रेण सह लयं प्राप्नोति मास्तु मास्तु मम समुद्रः मास्तु तदा समुद्रः वदति इदानीं पश्यतु भवान् भवती का अस्ति इदानीं नदी न समुद्रः तद्वत् एतस्य शास्त्रस्य गहन अध्ययनं कुर्वन्तः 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 वयमपि तत्र लयं प्राप्नुमः एतदेव शास्त्ररीतिः इत्युक्ते एवमेव गुरोः उपनिषत् इत्युक्ते गुरोः समीपम् उपविश्य सम्प्रदायरीत्या एतत् ज्ञानं श्रोतव्यं कथं श्रोतव्यं भक्त्या आदरेण श्रद्धया एषा ब्रह्मविद्या श्रोतव्या देवगीतायामपि कृष्णः वदति परिप्रश्नेन सेवया इति विधानं करोति एवं शृणोतु भवान् इति विधानं करोति पुनः पुनः शृणोतु श्रवणायापि कश्चन कालः अपेक्षितः शङ्करविजयेपि एका कथा आगच्छति एकः गत्वा शङ्करस्य समीपं वदति अहं भवतः समीपे स्थित्वा मम सन्देह निवारणं कर्तुम् इच्छामि तदा उक्तवान् इति अपरः भवान् कमपि सन्देहं प्रष्टुम् इच्छति चेत् पृष्ट्वा गच्छतु यथा केचन जनाः आगत्य सन्देहं पृष्ट्वा गच्छन्ति एवं भवान् सन्देह निवारणं प्राप्य गच्छतु अत्र भूत्वा गुरोः सान्निध्ये सन्देह निवारणं करोमि इति चिन्तयति चेत् एकः अपायः अस्ति किञ्चित् कालानन्तरं भवतः सन्देहः एव न भवति तस्य आचार्यस्य सान्निध्य बलेन भवतः सर्वे सन्देहाः अपगताः भवन्ति भवतः पुनः प्रष्टुं सन्देहः इति एकं कार्यं न भवति रमणभगवतः विषये बहूनां एतदेव भवति सन्देहं प्रष्टुम् इति विदेशीयाः बहवः आगच्छन्ति यदा आगत्य उपविशन्ति तदा तस्तेषां पुरतः सन्देहः एव न भवति किमपि प्रष्टव्यं नास्ति वक्तव्यं नास्ति सर्वं सन्देहं स्वीकृत्य अस्य पुरतः उपविश्य उत्थाय गच्छन् सन्देहाः निवृत्ताः अनन्तरं पुनः सन्देहः आगच्छेत् न्यूनातिन्यूनं तस्य सान्निध्य बलेन सः सन्देहः प्रश्नः न भवति एवं तस्मिन् सान्निध्ये भूत्वा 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 यदा अवलेहः भवति तद्वत् तत्रैव भूत्वा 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 एतत् ज्ञानम् अब्सार्ब् करणीयम् एतद् अन्तः स्वीकरणीयम् एषा एव ऋषीणां विद्या तर्हि सन्देहः एव न प्रष्टव्यः वा इति न एषा एवम् एका स्थितिः अस्ति अतः सः अनुभवरसः सीप् कुर्यात् अन्तः पक्वतायाः रसः सः तादृशम् आगतं चेत् मन्दं सन्देहाः स्वयमेव अपगताः भवन्ति तदा कस्मिन्नपि शुभमुहूर्ते तस्य ज्ञानोपदेशस्य गुरोः उपदेशस्य प्रत्यभिज्ञा तस्य नाम प्रत्यभिज्ञा इति वदन्ति प्रत्यभिज्ञा रेकग्निशन् कार्यं करोति तदा गुरूपसक्तेः नाम एव उपनिषत् इति वयं वदामः उपनिषत् इत्युक्ते ब्रह्मविद्या पुस्तकस्य नाम मात्रं न एतत् ब्रह्मविद्या एव उपनिषत् ज्ञानिनः समीपं गत्वा किमपि पृष्ट्वा जानाति इति उपनिषदः एषः राजमार्गः अस्ति
एतस्य उदाहरणं वयं पश्यामः इत्युक्ते तायुमानवर् स्वगुरोः समीपं बहुकालम् आसीत्, बहुकालं भूत्वापि सः किमपि उपदेशं न प्राप्तवान्। तदेव वदति, मूलन् मरबिल् वन्द मौनगुरुवे इति स्वगुरोः विषये सः लिखति। तिरुमूलर् सम्प्रदाये आगतः तस्य गुरुः अन्ते यदा प्रस्थानं करोति तदा तिरुमूलर् तस्य पादौ गृहीत्वा वदति, भवान् मां न उपदिष्टवान्। तदा सः निश्चलो भव, सुम्मा इरु इति उपदेशं कृत्वा सः गतवान्। एष एव उपदेशः, ज्ञानमत्तगजमेन वळर्ताय्। सः वदति, भवान् मां ज्ञानमत्तगजं कृतवान्। केवलं मत्तगजः न, ज्ञानमत्तगजः। मत्तगजः किं करोति? मदोन्मत्तः गजः। यदा गजस्य मदः अधिकः भवति, यस्मिन् स्थाने येन सः बद्धः तत्सर्वं छित्त्वा भित्त्वा स्तम्भं भित्त्वा यथा सः गजः मदोन्मत्तः धावति, तथैव एषः अपि साधकः मुमुक्षुः यदा मुमुक्षुतां प्राप्नोति तदा संसारस्य बन्धनानि छित्त्वा सः अग्रे गच्छति। एषा एव उपनिषत्। उपनिषत् किं? सुम्मा इरि, एतदेव उपनिषत् अस्ति। किन्तु शिष्याय यदुपदिश्यते तत्र वदति, शिष्यस्य मनोभावः अपि बहु मुख्यः। गुरुः यद् उपदिशति तद् तेन द्रष्टव्यं। गुरुः इदानीं रात्रिः इति वदति चेत् सः रात्रिं पश्येत्। तादृशी भक्तिः अस्ति चेत् उपदेशसमये एव तस्य ज्ञानं, तस्य साक्षात्कारः भवति। अस्य उपदेशस्य नाम एव उपनिषत् इति अस्ति। अतः वयम् अद्य प्रारम्भं कृतवन्तः। एतस्य इतोपि कश्चन विस्तरः अपि अस्ति, तस्यापि वयं किञ्चित् अध्ययनं कृत्वा कठोपनिषदः प्रवेशं वयं कर्तुं शक्नुमः। वयं जानीमः 10 प्रसिद्धाः उपनिषदः सन्ति। ईश, केन, कठ, प्रश्न, मुण्डक, माण्डूक्य, तैत्तरीय, मुण्ड, माण्डूक्य, तित्तिरि, ऐतरेय, बृहदारण्यक, छान्दोग्योपनिषदः। 10 उपनिषदः प्रसिद्धाः सन्ति। सर्वासाम् उपनिषदां भाष्यमपि शङ्कराचार्यः एतासां रचितवान् अस्ति। तेनैव एतासाम् उपनिषदां प्राधान्यमपि वयम् अवगच्छामः। उपनिषत् यत् ज्ञानं ददाति तस्य कश्चन परिचयः अस्माकं सर्वेषां कार्यकर्तॄणामपि भवतु इति धिया एषः अद्य उपक्रमः प्रारब्धः अस्ति। पुनः वयम् अग्रे एतस्य विषये पठनं करिष्यामः।